तथा परीक्षितेति च यदिच्छया कुतो धर्म इति च वाक्यात् राजरक्षापि स्वइच्छया न कुत इत्या द्विजवर्य शिक्षेदिति भगवद्भक्ता ब्राह्मणा द्विजवर्या तेषामेव धर्म सूक्ष्म परिज्ञानम नारायण पराविप्रा धर्म गोयम परमिदु इति वाक्यात् बोधिता शरदे समागमनात्मः महाभागवत इति भगवद्भक्तेषु अपि महान् अनेन तयं सूचितं सर्वत्र भगवत भजनं प्रवृत्ति भूमे भगवत भार्यापि हेतुवशात् अन्य पालकत्वेन तन्निराकरणेन च भगवत धर्म प्रवृत्ति परत्वं धर्मस्य च भगवद्धियत्वेन च परिपालनमिति हेतु आश्चर्य भगवद्भक्तानां कार्यवेशस्य अयुक्तत्वाच्च भगवद्वाक्यत्वे अपि स्वरूप आविष्टत्वात् तथा तेवा परम भागवतत्वं न भवेदिति उभयत्र आश्चर्यम् आश्चर्य समर्थयितुं कालकृतम् एतत् न भगवत् प्रेरणयति ज्ञापितुमः यथा इति श्रुत्यां जन्मकाले अभिजातं जातकं तत को विदानि पुनः तेव विप्रेषु महान् गुणो यस्य ब्रह्मण्येति यावत् अतः कालकृत शुभफलसिद्धि इदानीं तस्य भूरक्षणस्य उत्तरतपि अनुरक्ति सिद्धये पुत्रान् उत्पादितवान् इत्यः स उत्तरस्येति मातुल कन्या परिणयनं लोके विहितं स्मृतो निषिद्धं लौकिक धर्माणां दृष्टान्तीकरण प्रस्तावे मातुलस्य एषा भाग इति अत्र निरूपणात् मातुलस्य असुता मूढा मातुगोत्रां तथैव च समान प्रवणां चैव त्यक्त्वा चान्द्रण्यं चरेदिति स्मृति अतः केवलं धर्मार्थं तादृशो विवाहो न कर्तव्य लौकिक बल शरीरादि अपेक्षया तु कर्तव्येव अतः उत्तरस्य मातुलस्य च समान बल सिद्धे इरावतीम् उपेमे नाम्ना च वैष्णवत्वं सूचितं सरपृथ्वी रसवत्वात् तस्य अनुत्पन्नश्च बलं तदुपभोगात् स्वस्य च अलौकिकं सौख्यं च सूचितं श्रुतो रोदसी स्वकथनात् भगवत् परिपाल्यत्वं च तस्य चत्वार पुत्रा जाता श्रुतानिति स्वतः चतुर्दिक्षु रक्षा चतुर्विंश पुरुषार्थ सिद्धि च तार्थ एव भविष्यति न अधिकोत्पादनम् आदिदैविक प्रकारेण अश्वमेधकरणं पूर्ववत् आज जहारेति त्रिविधो अपि दोष तावदेव निवृत्तिति न अधिकरणम् गंगायामिति च गंगा गर्भभूमो भूरि दक्षिणानिति च सभार्य यज्ञ पुष्टा इति ज्ञापनाति धर्मस्य पांडव एव एक निष्ठता कुलाचार्य कोपय एव अनेन गुरुत्वेन स्वीकृत इत्यासारद्वयमिति सरस्तंभे जातकूपः एवं भूरि दक्षिणा ब्राह्मण संपतो याग आदिदैविको जात इत्या देवा अत अक्षि गोचरा इति हविर्भाग भुजो ये देवाः भगवद अंशभूता आदिदैविका त एव वैदिक मंत्रेण प्रतिपाद्य मंत्र प्राधान्यात् अंधपक्षेन आध्यात्मिकाः त एव ज्ञान रहिता क्रियमाण कर्म शेषभूता आदिभौतिका भूत संस्कारकाः उत्तमास्तु भगवत अंशभूता भगवान एव प्रत्यक्ष एवं सामान्य धर्मं विशेष धर्मं च उक्त्वा आदिदैविक आत्मख्यापनार्थं धर्म प्रतिपक्षे निग्रमः निजग्राहयति अन्यथा पांडवानामेव अस्यापि निगमनम् उचितं स्यात् पांडवे कलिभीते एव गतम् अयं तु तमपि निजग्राहयति और उत्कर्ष कच्चिदिति कुरुक्षेत्रे कलेवर स्थानरूपमः नृपलिङ्गधरमिति कले रूपत्रयं पापं क्षुद्रम् उभयो विशिष्टो राजा च ततो उभय विशिष्टो राजा आदिदैविक रूपं तदा नृपलिङ्गधरमिति पशुषु पुत्रेणापि सहिता गौमूर्तिना त्वेन च व्यपदिश्यते मातुर् अभिगच्छन्ति इति श्रुते अतएव कलिस्पर्श योग्यं रूपं प्रदर्शितं सकटम् आरुह्य गां बलिवर्धं च योजयित्वा लम्बमान पदेन ग्रन्थम् अथवा विजित्य गोमिथुनं सविषये नयनं राजानम् पापादिष्टात्वात् धर्म भूत्वा वाक्यानां श्रवणम् असतो श्रवणं दर्शनं च इति निजग्रह सामर्थ्यम् इदानीमन्तरं मद भाषा परिज्ञाने अपि दर्शन नियमनादिकं संभवति अस्मिन् वाक्ये सौनकस्य सन्देहो जात कलि अन्य
क्षुद्रचु अन्य इति तस्मिन् वा आविष्ट कलिर अपि अन्यायिनं वा मार इति अविद्यापि चकारेण पदार्थद्वय कथनेन एक क्रियायां समुच्चय पतिति अतः पुच्छति कस्य हेतु इति द्विजवजय ही राज्ञां जय कर्तव्य न तो कालस्य साधारत्वात् व्यर्थ कले निग्रह कालस्य साधन निमित्तत्वात् तथैव काल निर्णय का कले निमित्तं च राजस्य प्राप्तत्वात् अतो हेतु भावात् अशक्यत्वात् च निग्रह अनिग्रहे काल निग्रह भावात् प्रश्न तथापि नोप कालवद् छिन्नं राजा तद विशेषत्वेन क्षुद्रम अजानमः नो देह चेन्न दगति क्षुद्रस्य कथं स वेश कृतो वा प्राप्त तथा भूतस्य वा कथं पदार्था गोताड अतः संध्या निवरार्थं तत्कथेत्याह तत्कथ्यतामिति अन्य निषेधार्थं संबोधयति महाभागेति महत्तभाग्यं यद् भगवत् कथायां नियुक्त तदभिघ्नस्य अतः स्वार्थ विरोधित्वेन कथनीयम् अन्यथा न इत्या अदि कृष्ण कथाश्रयमिति कृष्ण कथायाश्रय तत्कथायां भगवत् कथा वर्तयति यदि तदा कथ्यताम् भगवत् कथा आधारत्वाभावे अपि वस्तुतो भगवदीया एतत् सम्बन्धिन्यम् अन्यानपि या कथा तद आश्रयत्वे अपि कथ्यतामित्याह अथवेति भक्ति रसास्वाद अवतारमिति अनेन भक्ति रस स्पर्श भाव कथा राहित्यं तेषां सूचितम् सतामिति अनेन व्यामोनार्थम् अन्यथा कथा निवारिता पुरुष सुखम ब्रह्म सुखम अर्थ सुखम च ददाति इति मकरंद गमने चेति संज्ञां खस स भगवत चरणारविंद एकनिष्ठ प्रेम सेवायाम् आविर्भाव स्वरूपो भक्ति एक भोगो विशेषतो निर्वचनां शक्य यदार्थं सर्वोऽपि भक्ति मार्ग शास्त्रं च तदा साधनायुक्तानां कथया शास्त्रार्थ परिज्ञानं भवति अतः प्रमाण कथा प्रमेय कथा वा तदा आश्रिता चेत् तदा कथनीयम् अन्यथा अस्यापि संदेहात् पादकत्वात् च सत्वम् आसन्न आलाप असतां वा आलाप उभयस्य उभयं प्रतियोगी तादृशी किं प्रयोजनं ननु इष्ट आलाप पुष्टिकरा इति कालगमनमेव प्रयोजनं ततः आयुषो यदप्राव्याय इति कोटि सुवर्णैरपि यदा आयु क्षणमात्रम् अलभ्यं तादृशस्य आयुषो अपव्यय अन्यायो अतः आयुर्क्षय करणात् न वक्तव्यं सत्रारम्भं च आयुर्वृद्ध्यार्थमेव इत्या क्षुद्र आयुषमिति अल्पायुषं प्राणिनां मरणम् आवश्यकत्वमतां मरणं क्लेशनिवृत्त्यार्थम् अमृत इच्छतामर्थे मृत्योरिहो परमृत इति सम्बन्धः पूर्वेण वा क्षुद्र आयुषां किम् अन्येव सदा आलापयति च सहस्र संवत्सर सत्य अमृतं भावी भवेति इति निश्चयम् विद्यमानायां च मृत्युबाधक आदिदैविक च स अतो यज्ञ भोगार्थं या आहूतः अवस्थाभेदेन पशूनां तद्भागवत्वात् मृत्यु वै एष नियते यत् पशुरिति श्रुते रौद्रिकवीति च न्यायेन अवस्थाभेदेनापि हविर्भाक्त्वं सामित्रं पशुहिंसनं तथा कर्माणि देवताया अपेक्षा सूचिता अधर्म कोटित्व भावय भगवान् इति किमति यद्यवं तदा न कथ्येति ततोऽपि किम् एतदर्थमिति लोके को अपि न म्रियताम् आत्मसत्रेण आविर्भूते अमृतेन पीतेन अमरायो भवन्तु सर्वे मध्ये अपि न म्रियताम् इति अर्थं निश्चित्य तन्निर्वाहार्थं परमम् परमर्षिभिः च आह्वानं समर्थेव भगवान् इहाम् आहूतः स च आदृश्य कथारूपेण समागतः अतएव अहो इति आश्चर्यम् अत लोके हरिकथामृतं वच पीयत अयम् अर्थः अस्माभिः सत्रं समारब्धं स्व अपकीर्ति निवारणार्थं सत्रे समारब्धे सर्वं मियन्ति यह सत्रा या गुरुत इति श्रुते किमिति एते सत्र इति च तथा तद्दोष परिहारार्थं ऋषिभिरेवं विचारितम् अतः भगवान् हार्तव्यं यागश्च तत्र समर्पणीयम् मृत्युश्च तत्र दोष परिहारार्थं ऋषिभिरेवं विचारितम् अतः भगवान् हार्तव्य यागश्च तत्र समर्पणीयम् मृत्युश्च सा मित्र कर्मणि
तथा अस्मदापि कीर्ति भविष्यति तथा भगवता तथैव संपादितं स्वयं आगत कथा रूपेण वा समागत तद्वारा इयं तुम आश्चर्यम् अतो दष्टद्वारा एव प्राणिनाम् अमृतं भविष्यति अनता वरादिद्वारेण अष्टद्वारा तस्सिद्धे अतः आश्चर्यस्य सिद्धत्वात् भगवच्चरित्रमेव वक्तव्यं त्वया न अन्यदिति ननु ते स्वतः एव स्वमृत्युं निवारयिष्यन्ति किं भवत्प्रयासेनेति तत्राह मन्दस्येति मंदस्य अलस्य च अनेन कर्माभाव सूचित मंदा प्रज्ञायस्य ते ज्ञानभाव मंद आयोरस्य ते भक्ति भाव तस्य नक्तम वयम रात्रि संबंधी आयोर निर्व्याह्यते दिवाच आयुर व्यर्थ कर्म भेदति च अतः सर्वस्यापि आयुषो अन्यत्र विनियोगात् न तेषां सामर्थ्यम् भगवत कथा आश्रयत्वं कलि निग्रहस्य मत्वा तस्य प्रस्तावनामः यदा परीक्षिदिति कुरु जांगल देशे हस्तिनापुर देशे अवसद तथा निज चक्रवर्ती कलिम प्रविष्टम सुयोजनीयम अभूत इति वाच पांडवरेव राजस्य साधितत्वाद निष्कंटके राज्ये स्वयं उपविष्टो नाम मात्रेण राजेति हृदये दुःखमासीत् तथा कलि प्रवेश श्रुते विशेषेण शिक्षणं समागतमिति प्रोत्साहोजात तथापि राज्य धर्म प्रविष्ट इति अनति प्रिया वार्ता राजा आज्ञा करेण कलि तत्व प्रयोजक तत्कर्णे तयेव मारणीय दैत्य पक्षपाता भावे हृदय पूर्वक आज्ञा उल्लंघनम सामर्थ्यात् तस्मात् दैत्यवदे न दोषेति संयोग शौर्यः युद्धसुर सरासनम आदते दुरादेवतान् मारयिष्यामीति देवास्वानां दैत्याभिमुखता न संभविति श्यामं तुरंग योजितं रथमारोहि राजत्वज्ञापनया स्वालंकृतमिति रत्नादिघटितं मुगेन्द्रध्वजमिति च स्वस्य असाधारणं चिह्नं कलि च गजरूपेति च गर्दभो रूपो वा सिंहरूपेण भगवता दैत्येन्द्रियवदाद्वा पुमां नित्यसहाय